ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया
तथा मां कुरु कल्याणी कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः।
हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी
कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरे नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी, कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरे नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी, कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी, कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरे नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी, कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरे नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी, कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरे नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी, कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरे नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी, कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरे नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी, कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरे नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी, कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरे नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी, कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरे नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी, कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी, कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरे नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी, कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरे नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी, कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरे नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी, कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरे नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी, कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरे नमः।
हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरे नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरे नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरे नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरे नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरे नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरे नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरे नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरे नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरे नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरे नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरे नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरी नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरे नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरे नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौरे नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तिकान्तां सुदुर्लभाम्।
ॐ ह्रीं गौर्ये नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी, कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौर्ये नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी, कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौर्ये नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी, कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौर्ये नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी, कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौर्ये नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी, कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौर्ये नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी, कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौर्ये नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी, कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौर्ये नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी, कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौर्ये नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी, कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौर्ये नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी, कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौर्ये नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी, कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौर्ये नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी, कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौर्ये नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी, कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौर्ये नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी, कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौर्ये नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी, कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौर्ये नमः। हे गौरी शङ्करार्धाङ्गी, यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी, कान्तिकान्तां सुदुर्लभाम्। ॐ ह्रीं गौर्ये नमः। हे गौरी शङ्करार्धाङ्गी,
यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौर्ये नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौर्ये नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौर्ये नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौर्ये नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौर्ये नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौर्ये नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौर्ये नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। ॐ ह्रीं गौर्ये नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्।